ॐ नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयते। ॐ नमो भगवते वासुदेवाय। अथ सप्तदशोऽध्यायः। मैत्रेय उवाच एवं स भगवान् वैन्यः ख्यापितो गुणकर्मभिः छन्दयामास तान् कामैः प्रतिपूज्याभिनन्द्य च ब्राह्मणा प्रमुखान् वर्णान् भृत्यामात्य पुरोदशः पौरां जानपदान् श्रेणिः प्रकृतिः समपूजयत्। विदुर उवाच कस्माद्दधार गोरूपं धरित्री बहुरूपिणी यां दुदोह पृथुस्तत्र को वत्सो दोहनं च किम्। प्रकृत्या विषमा देवी कृता तेन समा कथं तस्य मेध्यं हयं देवः कस्य हेतोरपाहरति। सनत्कुमारात् भगवतो ब्रह्मन् ब्रह्मविदुत्तमात् लब्ध्वा ज्ञानं सविज्ञानं राजर्षिः कां गतिं गतः। यच्चान्यदपि कृष्णस्य भवान् भगवतः प्रभोः श्रवसु श्रवसः पुण्यं पूर्वदेह कथाश्रयम्। भक्ताय मेऽनुरक्ताय तव चादोक्षजस्य च वक्तुमर्हसि यो तुह्यद् वैन्यरूपेण गामि माम्। सूत उवाच चोदितो विदुरेण एवं वासुदेवकथां प्रति प्रशस्य तं प्रीतमनः मैत्रेयः प्रत्यभाषत। मैत्रेय उवाच यदाभिषिक्तः पृथुरङ्गविप्रये रामन्त्रितो जनतायाश्च पालः प्रजानिरन्ये क्षितिपृष्ठयेत्य क्षुत्क्षामदेहापतिमभ्यवोचन्। वयं राजन् जाठरेणाभितप्ता यथाग्निना कूटरस्थेन वृक्षा त्वामद्य यातः शरणं शरणीयं यशादितो वृत्तिकरः पतिर्नः। तन्नो भवानी हतुरा तवेन्नं क्षुधार्दितानां नरदेव देव यावन्ननं क्षामः उज्जितोर्जा वार्तापतिस्त्वं किल लोकपालः। मैत्रेय उवाच पृथुप्रजानां करुणं निशम्य परिदेवितं दीर्घं दद्यौ कुरु श्रेष्ठ निमित्तं सोन्वपद्यत। इति व्यवसितो बुद्ध्या प्रगृहीतशरासनः सन्ददे विशिखं भूमे क्रुद्धस्त्रीपुरः यथा प्रवेपमानाधरणे निशाम्योदायुधं च तं गौः सत्यपाद्रवदभीता मृगेव मृगयो द्रुता तामन्वधावत्तद्वैन्यः कूपितोऽत्यरुणे क्षणः शरं धनुषि संधाय यत्र यत्र पलायते सादिशो विदिशो देवी रोदसी चान्तरं तयोः धावन्ति तत्र तत्रैनं ददर्शानुद्यतायुधं लोकेनाविन्दतः त्राणं वैन्यान् मृत्योरिव प्रजाः त्रस्ता तदा निववृते हृदयेन विधूयता। उवाच च महाभागं धर्मज्ञापन्नवत्सलय त्राहि मामपि भूतानां पालनेव स्थितो भवान्। सत्वं जिगांससे कस्माद् दीनामकृतकिल्बिषाम् अनिश्यत कथं योषां धर्मज्ञ इति यो मतः। प्रहरन्ति न वै स्त्रीषु
कृतागः स्वपि जन्तवः किमुत त्वद्विदाराजन् करुणादीनवत्सलाः मां विपाट्याचरां नावं यत्र विश्वं प्रतिष्ठितम् आत्मानं च प्रजाश्चेमा कथमम्बसिदास्यसि पृथिरुवाच वसुदे त्वां वदिष्यामि मच्छासनपरङ्मुखीं भागं वरिष्या वृङ्क्ते न तनोति च नो वसु यवशं त्यज्यनो दिनं नैव दुग्धौदसंपयः तस्यामेवं निदुष्टायां दण्डो नात्र न शस्यते त्वं खल्लु सदिवीराणि प्राक्सृष्टानि स्वयंभुवा न मुञ्चस्यात्मरुद्धानि मामवज्ञाय मन्दरी अमूषां च्युतपरितान् मार्तानां परिदेवितं समयिष्यामि मदबाणैर्भिन्नायास्तव मेधसा पुमान्योऽसि दुतक्लीब आत्मसम्भावनोदमः भूतेषु निरनुक्रोशो नृपाणां तद्पदो वद त्वं स्तब्धां दुर्मदां नीत्वा मायागां तिरससरेः आत्मयोगबलेनेम धारयिष्याम्यहं प्रजाः एवं मन्यो मयीं मूर्तिं कृतान्तमिव बिभ्रतं प्रणता प्राञ्जलिः प्राह मयि सञ्जातवेपथोधरोवाच नमः परस्मै पुरुषाय मायया विन्यस्तनानातनवे गुणात्मने नमः स्वरूपानुभवेन निर्धुताय द्रव्यक्रियाकारकविभ्रमोर्मयि येनाहमात्मा यतनं विनिर्मिता धात्रा यतोऽयं गुणसर्गसङ्ग्रह स एव मां हन्तुमुदायुधाश्वरा नृपस्थितोऽन्यं शरणं कमाश्रये एतदादावसृजच्चराचरं स्वमायात्माश्रया वितर्कया तयैव सोऽयं किल गुप्तमुद्यतः कथं नु मां धर्मपरो जिगांसति नूनं बते शस्य समीहितं जनेः तन्मायया दुर्जया कृतात्मवे न लक्ष्यते यस्त्वकरोदकारय यूनेक एका परतश्च ईश्वरः सर्गादियोऽस्यानुरुणोद्धि द्रव्यक्रियाकारकचेतनात्मवे तस्मै समुन्नद्ध निरुद्धशक्तये नमः परस्मै पुरुषाय वेदसे स वै भवानात्मविनिर्मितं जगत् भूतेन्द्रियान्तःकरणात्मकं विव संस्थापयिष्यन्न च मां रसातलाय दव्युज्जहारां वस आदिशूकरः अपामुपस्ते मयिनाप्यवस्थिताः प्रजा भवानद्यरिरक्षिषु किल सबीरमूर्तिः समबुद्धरादरो यो मां पयशुग्रसरोजिगांससि नूनं जनेरिहितमीश्वराणामस्मद्विदैस्तद्गुणसर्गमायया न ज्ञायते मोहितचित्तवर्तमवेश तेभ्यो नमो वीर यशस्करेभ्यस्तेभ्यो नमो वीर यशस्करेभ्य ओं जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुविजये दारिद्र्यनिग्रहो नाम सप्तदशोऽध्यायः।